ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु ठञधिकारस्य प्राग्दिव्यतीयप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। तस्मिन् 11 पाठे वयं सर्वादौ सूत्रं पठितवन्तः। द्विगोष्ठंश्च, यद्यपि विगतपाठे एव इदं सूत्रम् अस्माभिः आरब्धमासीत्, परन्तु अस्य सूत्रस्य अपेक्षितः अवशिष्टः कश्चन विचारः, उदाहरणादिसिद्धिपरकः विचारः, सः अस्माभिः गते पाठे दृष्टः। तत्र द्व्याढकीना इति रूपं साधितं खप्रत्ययपक्षे। ततः द्विगोः इति ङीप् भवति तत्र ठञः पक्षे, यतः पक्षे ठञ् अपि द्विगोष्ठंश्च इत्यनेन विधीयते इति कृत्वा तत्र अस्माभिः ङीपि सति द्व्याढकी इति रूपं साधितं। तदनन्तरं द्व्याचितिकी, द्व्याचितीना, द्व्याचिता इति रूपत्रयं साधितं। सम्यक्। तत्र द्व्याचिते सम्भवत्यवहरति पचति इति एतस्मिन् रूपे इति एतस्मिन् अर्थे अस्माभिः इमानि उदाहरणानि साधितानि। तदनन्तरं द्विपात्रिकी, द्विपात्रीणा, द्विपात्री इति इमानि रूपाणि अपि द्विपात्रे सम्भवत्यवहरति पचति इत्यस्मिन् अर्थे अस्माभिः साधितानि। ततः परं तत्र अग्रिमं सूत्रम् अस्माभिः पठितं कुलिजाल्लुक्खौ च इति। तत्र कुलिजशब्दात् द्विगोः सम्भवत्यादिषु अर्थेषु लुक्खौ वास्तः, लुक्खौ इत्येतौ विकल्पेन भवतः इति रूपम् अस्माभिः, इति सूत्रस्य अर्थः अस्माभिः पठितः। चात् नाम च ग्रहणसामर्थ्यात् प्रकृतेष्ठन् प्रत्ययोऽपि भवति इति तत्र दृष्टं। ततश्च लुगभावे ठञः श्रवणम् इति भवति। नाम अत्र लुकः अपि विकल्पः भवति, अतः तस्य अभावे सति ठञ् अपि प्रत्ययः अत्र दृश्यते। तेन तत्र द्विकुलिजे सम्भवत्यवहरति पचति इत्यस्मिन् अर्थे इमानि क्रमशः उदाहरणानि अस्माभिः पठितानि। तत्र द्विकुलिजी, द्विकुलिजीना, द्विकुलिजिकी, द्विकुलिजिकी, द्वैकुलिजिकी इति रूपं तत्र ठञः पक्षे अपि दृष्टम्। अन्यानि तु तत्तत्प्रत्ययपक्षे दृष्टान्येव रूपाणि। ततः परं तत्र सूत्रम् अस्माभिः पठितं तदस्य परिमाणम् इति। तदस्य परिमाणम् इत्यस्मिन् अर्थे तत्र प्रथमान्तात् यथाविहितं प्रत्ययाः भवन्ति इति अर्थः अस्माभिः दृष्टः। प्रस्थं परिमाणम् अस्य प्रास्थिको राशिः इति विशेषः तत्र दृष्टः। किञ्च प्रकृते संख्याशब्दः अपि परिमाणत्वं भजते इति व्याख्यायां भाष्यप्रामाण्यपूर्वकं तत्र अस्माभिः विचारः कृतः। ततः परं तत्र संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इति सूत्रं तत्र अस्माभिः आरब्धं, तस्य पठनम् आरब्धं। तत्रैव तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः, यत् संख्यावाचकात् शब्दात् तत्र
परिमाणम् इत्यर्थे प्रथमान्तात् सङ्ख्यात्मकपरिमाणवाचिनः शब्दात् यथाविहितं प्रत्ययाः भवन्ति इति सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः। तत्र च वार्तिकमपि पठितं। संज्ञायां स्वार्थे प्रत्ययो वाच्यः, नाम प्रकृतिसङ्ख्यावाचकात् स्वार्थे प्रत्ययः वक्तव्यः इति उच्यते। परन्तु तदस्य परिमाणम् इत्यस्मिन् अर्थे अपि अत्र प्रकारान्तरेण तत्र सङ्ख्यार्थे, नाम दशान्ताः याः सङ्ख्याः वर्तन्ते ताः सङ्ख्याः तत्र सङ्ख्यार्थे अपि भवन्ति, सङ्ख्येयार्थे अपि भवन्ति। सङ्ख्येयार्थे तत्र स्वीकर्तव्ये तत्र द्वित्वं बहुत्वं च भवति द्व्येकयोर्वचनैकवचने इति नियमात् इति च कश्चन विचारः अस्माभिः तत्र कृतः। तत्र च उक्तं यथा यद्वा द्व्येकयोः इतिवत् सङ्ख्यामात्रवृत्तेः परिमाणिनि प्रत्ययः, नाम परिमाणिन्यर्थे अपि अत्र प्रत्ययः भवितुम् अर्हति। स च प्रत्ययः प्रकृते द्व्येकयोर्द्विवचनैकवचने इति प्रमाणं पुरस्कृत्य साध्यते। तत्र च व्याख्यात्रा उक्तं यत् यद्वा इत्यतः पश्यन्तु, गतपाठे व्याख्याता अस्माभिः दृष्टः। द्विशब्दस्य एकशब्दस्य च सङ्ख्येयवृत्तित्वे अपि द्व्येकयोः इति समासवृत्तौ एकत्वद्वित्वपरत्वम् अभ्युपगम्यते। अन्यथा द्व्येकयोः इति द्विवचन अनुपपत्तेः तद्वत् पञ्चकाः शकुनयः इति तद्धितवृत्तावपि पञ्चन् शब्दस्य पञ्चत्वसङ्ख्यापरतया पञ्चत्वं परिमाणम् अस्य इति सामानाधिकरण्यं स्वीकृत्य पञ्चत्ववाचिनः पञ्चन् शब्दात् पञ्चत्वरूपपरिमाणवति प्रत्ययः उपपद्यते इत्यर्थः। नाम अर्थद्वये तर्हि अत्र युक्त्या, एकं तु वार्तिकं साक्षादुक्तमेव, परिमाणिन्यर्थे अपि प्रकृते तत्र सङ्ख्यार्थे सङ्ख्यां स्वीकृत्यापि तत्र अस्माभिः परिमाणिन्यर्थे अपि प्रत्ययः साधयितुं शक्यते इति एतावान् विषयः अस्माभिः गते पाठे विस्तरेण तत्र प्रतिपादितः वर्तते। तत्र सङ्ख्यायां स्वार्थे उदाहरति पञ्चैव इति तत्र एकम् उदाहरणं। पञ्चकाः शकुनयः इति सङ्ख्यार्थे पञ्चकाः इति रूपम् अस्माभिः साधितं। तत्र च अयम् अस्य आर्हीयप्रकरणस्य एतावान् विषयः यस्मिन् पाठे प्रवृत्तः सोऽयं पाठः 11 पाठः आसीत्। अधुना तावत् प्रकरणस्यास्य, नाम तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य अयं हि 12 पाठः अधुना आरब्धो भवति। समीचीनं। तर्हि तत्र उच्यते अग्रे, पश्यन्तु किं कथयति। परिमाणिनि प्रत्ययम् उदाहरति। प्रत्ययः सः एव वर्तते। परिमाणिन्यर्थः अधुना अत्र स्वीक्रियमाणः वर्तते। मूले पश्यन्तु, व्याख्याता तत्र इङ्गितं कुर्वन्नस्ति पञ्चपरिमाणमिति। मूले पश्यन्तु, पञ्चपरिमाणम् येषां वा, नाम एते ये शकुनयः वर्तन्ते तेषां परिमाणं पञ्च वर्तते। अतः एते शकुनयः अर्थात् पक्षिणः पञ्चकाः भवन्ति। सम्यक्, पञ्च एव शकुनयः अपि पञ्चकाः भवन्ति इति तत्र विशेषो भवति। अग्रे कथयति पञ्चत्वम् इत्यर्थः, नाम तदेव पञ्चपरिमाणानां पञ्चत्वम् इति अर्थः तत्र अवगन्तव्यः भवति इति। पञ्चानां भावः पञ्चत्वम् इति। पञ्चपरिमाणम् येषाम् इति पञ्चत्वं नाम परिमाणं तर्हि तत्र सामानाधिकरण्यं कुतः इति न शङ्कनीयम् इति ह्यः अपि उक्तमासीत्। पञ्च इति तु नित्यबहुवचने, परिमाणम् इति एकवचने कुतः, नाम पञ्चशब्देन तत्र पञ्चानां भावः अथवा पञ्चत्वं विवक्षितं भवति इति भावः। समीचीनम्। अग्रे कथयति
तत्र सङ्घ इति मूले पश्यन्तु, सङ्घे इति नाम उदाहरणं वक्ष्यते इत्यर्थः। समीचीनम्। सङ्घार्थ यतोहि अस्माभिः सङ्ख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इत्यस्य अर्थः कः दृष्टः इति चेत् तदस्य परिमाणमित्यर्थे प्रथमान्तात् सङ्ख्यात्मकपरिमाणिनः यथा विहितं प्रत्ययाः स्युः तत्र संज्ञा सङ्घः सूत्रम् अध्ययनम् एते यदा प्रत्ययानाम् अर्थाः विहितानां प्रत्ययानाम् अर्थाः गम्यमानाः भवन्ति तदा इति। सम्यक्। परन्तु परिमाणसमानाधिकरणवाचकात् प्रथमान्तात् अत्र प्रत्ययः भवति इत्यपि स्मर्तव्यम्। सम्यक्। सङ्ख्यायाश्च परिमाणत्वम् अत्र स्वीक्रियते इति अपि अस्माभिः गते पाठे प्रतिपादितं वर्तते। सम्यक्। अग्रे कथयति। पञ्चक इति पञ्चत्वम् अस्य सङ्घस्य परिमाणम् इत्यर्थः। तदुक्तम्। अग्रे आगच्छन्तु। नैव सङ्घे इति अग्रे कथयति उदाहरणं वक्ष्यते इत्यर्थः इति एतावद् उक्तं खलु अग्रे आम् उदाहरणमस्ति पञ्चक इति मूले पश्यन्तु पञ्चकः कथयति पञ्चत्वम् अस्य सङ्घस्य परिमाणम् इत्यर्थः इति। नाम सङ्घः तत्र विवक्षितः वर्तते पञ्चक इति शब्देन, परन्तु कीदृशः सङ्घः नाम समूहः। पञ्चत्वं नाम तस्मिन् पञ्च केचन वर्तन्ते इति वा न वा। पञ्चानां समूहः सङ्घः समूहः इति भावः। तावान् पञ्चत्वपरकं परिमाणम् अस्य वर्तते, अतः अयं सङ्घः पञ्चत्वयुक्तः वर्तते, अतः पञ्चकः अयं सङ्घः वर्तते। तर्हि प्रकृते अपि तत्र यथा विहितत्वात् कन् इति प्रत्ययः भवति। यथा सङ्ख्यावाचकः वर्तते, अतः सङ्ख्याभ्यस्तु तत्र सङ्ख्याया अतिर्दन्तायाः कन् इत्युक्तं वर्तते, अतः कनः अत्र प्रवृत्तिः भवति। कथयति अग्रे सङ्घस्य पञ्चत्वं तु अवयवद्वारा बोध्यं। नाम सङ्घः यः वर्तते समूहः यः वर्तते तस्य पञ्चत्वं तु अवयवगतं बोध्यम्। अवयवद्वारा नाम तस्य पञ्च भिन्नभिन्न अवयवाः वर्तन्ते, तद् अवयवमाध्यमेन पञ्चत्वं तस्य अवगन्तव्यं भवति इति भावः। सम्यक्। अग्रे कथयति सूत्रे इति व्याख्याता कथयति उदाह्रियते इति शेषः। सङ्घार्थे उदाहरणं दृष्टम्, इदानीं सूत्रार्थे उदाहरणं प्रस्तूयते। अष्टकं पाणिनीयम् इति कथयति सूत्रम् इति शेषः, नाम पाणिनीयं सूत्रम् इदम् अष्टकं वर्तते इति भावः। कथयति अग्रे अष्टौ अध्यायाः परिमाणम् अस्य इति विग्रहः। एवं रीत्या विग्रहः उच्यते। कथयति अत्र अष्टत्वम् अध्यायद्वारा सूत्रे अन्वेति। नाम अष्टत्वं यद् वर्तते तद् अध्यायद्वारा, नाम अष्टौ अध्यायाः वर्तन्ते, अध्यायद्वारा सूत्रे सम्बन्धं भजते, अन्वेति अन्वयं भजते इत्यर्थः। कथयति सूत्रशब्दस्य सूत्रसङ्घपरः। किं कथयति सूत्रशब्दश्च सूत्रसङ्घपरः। सूत्रशब्दः प्रकृते अत्र सूत्रसमूहपरः वर्तते। एकस्मिन् सूत्रे अष्टकत्वस्य असम्भवात्, नाम एकमेव यत् सूत्रं वर्तते तत् सूत्रं तस्मिन् सूत्रे अष्टकत्वं न सम्भवति, असम्भवः सः। अतः प्रकृते सूत्रशब्दद्वारा सूत्रसङ्घः सूत्रसमूहः अत्र अवगन्तव्यः भवति। सम्यक्। अतः प्रकृते अपि अष्टन् इत्यस्मात् शब्दात् तत्र प्रत्ययः भवति। अष्टपरिमाणम् येषां सूत्राणाम् इत्यस्मिन् अर्थे। समीचीनम्। अग्रे कथयति ननु एवं सति सङ्घग्रहणेन एव सिद्धे सूत्रग्रहणं व्यर्थं, यतः सूत्रसङ्घः एव खलु अपेक्षितः, सङ्घो नाम समूहः। अतः
पृथक्तया सूत्रग्रहणं कुतः क्रियते तद् व्यर्थम् इत्यतः अतः कथयति। किं कथयति? सङ्घशब्दस्येति। तत्र पश्यन्तु, मूले सङ्घशब्दस्य प्राणिसमूहे रूढत्वात् सूत्रं पृथगुपात्तं। नाम सङ्घशब्दः प्राणिसमूहे एव तत्र रूढः वर्तते, अतः सूत्रं पृथगुपात्तम्। अतः सूत्रशब्दः अत्र पृथक्तया गृहीतः अस्ति इति भावः। समीचीनं। कथयति अग्रे, पञ्चकम् अध्ययनम्। इदानीम् अध्ययनपक्षे उदाहरणं दीयमानं वर्तते। सङ्घार्थे उदाहरणं दृष्टं, सूत्रार्थे उदाहरणं दृष्टं, सर्वादौ तु संज्ञार्थे उदाहरणं दृष्टं, तदनन्तरं सङ्घार्थे दृष्टं, तदनन्तरं सूत्रार्थे दृष्टम्, अधुना अध्ययनार्थे अस्ति दृश्यमानं। सम्यक्। अतः तत्र कथयति पञ्चकम् अध्ययनम्। अग्रे कथयति पञ्चावृत्तयः परिमाणम् अस्य इति विग्रहः। पञ्च आवृत्तयः परिमाणम् अस्ति अस्य अध्ययनस्य, अतः इदम् अध्ययनं पञ्चकम् अध्ययनं वर्तते। अतः प्रकृते अपि अस्मिन् अर्थे पञ्चन इति शब्दात् कनिसति सङ्ख्यायाः संज्ञासङ्घसूत्राध्ययनेषु इत्यनेन तदेव यथा विहितत्वात् कनिसति न लोपः भवति। पञ्चक इति शब्दः सिद्धः भवति, सुप्रत्ययः, तस्य आमादेशः पूर्वरूपं च भवति, पञ्चकम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे उच्यते, अत्र किञ्चन वार्तिकं वर्तते। तद् वार्तिकम् इदानीम् अस्माभिः पठनीयं वर्तते। स्तोमे डविधिः इति। सम्यक्। स्तोमे सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। डविधिः, डस्य विधिः, डविधिः इति उच्यते। सम्यक्। तत्र डविधिः इति प्रथमान्तं पदं भवति इति वयं जानीमः। ततः वार्तिकस्य अर्थः उच्यमानः अस्ति। व्याख्यात्रा किं कथ्यते तत् पश्यामः। तदस्य परिमाणम् इत्यर्थे सङ्ख्यावाचिनः उपसङ्ख्यातव्यः इति शेषः। एतावतापि वार्तिकस्य अर्थः न स्पष्टः। व्याख्याता आरब्धवान् एव वार्तिकस्य अर्थं वक्तुं, तर्हि भोः भवान् वा पूर्णतया वार्तिकस्य अर्थं कथयतु। उपसङ्ख्यातव्यः, कः उपसङ्ख्यातव्यः इति चेत् डविधिः उपसङ्ख्यातव्यः, अर्थात् ड इति प्रत्ययः उपसङ्ख्यातव्यः, कर्तव्यः इत्यर्थः। स्तोमस्य विषये गम्यमाने कथयति तदस्य परिमाणम् इत्यर्थे सङ्ख्यावाचिनः। तत्र स्तोमशब्दः, स्तोमार्थः, स्तोमविषयः तत्र गम्यमानः स्यात्, अतः सङ्ख्यावाचकात् शब्दात् ड इति प्रत्ययः कर्तव्यः। सम्यक्। अत्र ड यः वर्तते तस्य डकारः यः वर्तते तस्य चुटु इत्यनेन इति संज्ञा भवति, अ इत्येव अवशिष्यते। सम्यक्। तस्य डित्करणस्य तु प्रयोजनम् अनुपदमेव ज्ञास्यते। टेः इत्यनेन सूत्रेण यस्मात् यस्याः प्रकृतेः सह डप् प्रत्ययः विहितः वर्तते भवति, तस्याः प्रकृतेः टेर्लोपः भवति। सम्यक्। इति वार्तिकस्य अस्य स्तोमे डविधिः इत्यस्य अर्थः भवति। समीचीनम्। अग्रे कथयति सामाधारमन्त्रसमूहे स्तोमशब्दः शक्तः इति कैयटः। सामाधारमन्त्रसमूहः कश्चन भवति। साम्नां मन्त्राः वा इति आधारशब्देन किं विवक्षितं कैयटेन इति तु द्रष्टव्यं। सामाधारमन्त्रसमूहः यः वर्तते तस्य
नाम तस्मिन् अर्थे, नाम तादृशसमूहार्थे स्तोमशब्दः शक्तः, नाम स्तोमशब्दः तत्र शक्त्या स्वीक्रियते अथवा शक्तः नाम प्रयुज्यते इति वा, अस्य अर्थः ग्राह्यः, शक्यः इति कैयटाचार्यः कथयति। अग्रे कथयति, मनुष्यादिसमूहे तु स्तोमशब्दः लाक्षणिकः इति तदाशयः। तत्र नाम सामाधारमन्त्रसमूहे स्तोमशब्दः उपयुज्यते इति तत्र शक्त्या सिद्ध्यति अयमर्थः। शब्दगतशक्तिः, शब्दगतधर्मः कश्चन भवति खलु। शब्देषु विद्यमान काचित् तत्र कश्चन गुणः भवति। केचन शब्दाः शक्त्या प्रयुज्यन्ते, केचन लक्षणया प्रयुज्यन्ते। शक्त्या नाम अभिधया, एवं खलु। कथयति, मनुष्यादिसमूहे तु स्तोमशब्दः लाक्षणिकः। मनुष्यादिशब्दे तु स्तोमशब्दः लक्षणया प्रयुज्यते इति भावः, एवं खलु। इति तदाशयः, इति कैयटस्य आशयः। सम्यक्। अग्रे कथयति, तदाह पञ्चदशमन्त्राः इति, पञ्चदशस्तोमः इति मूले पश्यन्तु। पञ्चदशमन्त्राः परिमाणम् अस्य पञ्चदशस्तोमः। स्तोमशब्दस्य अर्थः उक्तः सामान्येन। तत्र पञ्चदशमन्त्राः परिमाणम् अस्य इति पञ्चदशस्तोमः। तत्र पञ्चदशन् इति शब्दात् डप् प्रत्ययः भवति। पञ्चदशन् ड इत्यस्य यः डकारः वर्तते तस्य इतिसंज्ञा भवति, अ अवशिष्यते। ततः टेः इत्यनेन सूत्रेण टेर्लोपः भवति। पञ्चदशस्तोमः। पश्यन्तु, व्याख्याता कथयन्नस्ति अग्रे, पञ्चदशन् शब्दात् डप् प्रत्यये टेः इति टिलोपः, नाम डप् प्रत्यये परतः टेः इत्यस्य लोपः भवति। नाम इत्यनेन पञ्चदशन् इत्यत्र अन् इति यः टिभागः वर्तते तस्य लोपः भवति इति, एवं खलु। अतः पञ्चदश सुप्रत्ययः स्तोमशब्दः पुल्लिङ्गः इति कृत्वा पञ्चदश इति शब्दोऽपि अत्र पुल्लिङ्गे व्यवह्रियते। पञ्चदशः। सम्यक्। एवं सप्तदशः इत्यपि वर्तते। तत्र कथं विग्रहः, सप्तदशमन्त्राः परिमाणमस्य इति सप्तदशः स्तोमः। तत्र सप्तदशन् इति शब्दः भवति। सम्यक्। अग्रे कथयति, सामाधारभूतपञ्चदशमन्त्रसमूहः इत्यर्थः। कथयति, ननु डित्वा भावे अपि नस्तद्धिते इत्येव टिलोपसिद्धेः डित्वं व्यर्थम् इत्यतः। एवं खलु। यदि स्तोमे डविधिः इत्युच्यते, स्तोमे अविधिः इत्येव उच्यताम्। नस्तद्धिते इत्यनेन नान्तस्य पञ्चदशन् सप्तदशन् इत्यादिकस्य शब्दस्य अन् इत्येतस्य लोपः भविष्यत्येव खलु, वा न वा? अतः कुतस्तत्र डित्करणं कृतम् इति चेत् डित्करणं व्यर्थं न, तस्य प्रयोजनम् अस्ति। तत्र प्रयोगं कथयति, एकविंश इति, एवं खलु। एवं खलु कथयति, तत्र विग्रहं कथयति, एकविंशतिः मन्त्राः, एकविंशतिर्मन्त्राः परिमाणम् अस्य समूहस्य इति विग्रहः। एवं खलु कथयति, डप् प्रत्यये तिलोपः। कथयति, त्रिविंशतेर्डिति टिलोपः इति। त्रिविंशतेर्डिति टिलोपः इति न वक्तव्यं, वस्तुतः एषोऽपि भ्रान्तः वा इति भाति। तिलोपः इति वक्तव्यं। त्रिविंशतेर्डिति इत्यनेन तिलोपः क्रियते, न तु टिलोपः क्रियते। एतद् करेक्षन् कर्तव्यं। भवतां पुस्तके यदि सम्यक् अस्ति तर्हि सम्यक् इत्येव अहं चिन्तयामि। एवं खलु। इदानीम् एकविंशति इत्यस्मात् डप् प्रत्यये परतः नस्तद्धिते इत्यनेन ति इत्यस्य लोपः कर्तुं न शक्यते, वा न वा? टेः इत्यनेन अपि टेः लोपः यदि क्रियते तर्हि कस्य लोपः भविष्यति?
एकविंशति इत्यत्र तकारोत्तरवर्ती यः इकारः वर्तते तस्य एव लोपः भवति। एकविंशत् इति तावदेव अवशिष्यते। सम्यक्। अतः तत्र डित्करणम् अपेक्षितमेव। टेः नाम पञ्चदशन् सप्तदशन् इत्यादिषु तु अङ्गीकुर्मः नस्तद्धिते इत्यनेन टेर्लोपः भवति। परन्तु प्रकृते टेः लोपः चेत् प्रकृते नस्तद्धिते इत्यस्य प्रवृत्तिरेव नास्ति, नकारान्तं नास्ति, एकविंशतिशब्दः नकारान्तः नास्ति इत्येकं। किञ्च टेः इत्यस्यापि यदि प्रवृत्तिः स्यात् तर्हि न्यूनात् न्यूनं तत्र इकारः एव लोपं प्राप्नुयात्। अतः तिविंशतेर्डिति इत्यस्य प्रवर्तनाय तस्य डित्करणं वस्तुतः। अतः तिविंशतेर्डिति इत्यनेन डिति परतः विंशति इत्यस्य नाम एकविंशति इत्यत्र यः ति इति वर्तते तस्य समग्रस्यापि लोपः भवति। अतः एकविंश अ पुनः शकारोत्तरवर्तिनः अकारस्य लोपः एकविंश एकविंश सुप्रत्ययः सस्यरुत्तविसर्गे सति एकविंशः एकविंशतिर्मन्त्राः परिमाणम् अस्य इति एकविंशः स्तोमः इत्यपि तत्र अर्थः इत्यपि उदाहरणं तत्र सिद्धं भवति इति भावः। समीचीनम्। ततः कथयति अग्रे मीमांसकास्तु पृष्ठरथन्तरादिशब्दवाच्या प्रगीतमन्त्रसाध्या गुणवत्वेन वर्णात्मिका स्तुतिरेव स्तोमः। ते स्तोमस्य परिभाषाम् एवं कथयन्ति। तेषां शास्त्रे कश्चन प्रसङ्गः कश्चन स्तोमस्य काचित् व्याख्या अथवा किञ्चन लक्षणं किं पृष्ठरथन्तरादिशब्दवाच्या प्रगीतमन्त्रसाध्या गुणवत्वेन वर्णनात्मिका स्तुतिः एव स्तोमः। काचित् स्तुतिः वर्तते सा एतादृशी वर्तते। एवं खलु पृष्ठरथन्तरादिशब्दवाच्या पृष्ठरथादिशब्दैः सा वाच्या भवेत्। प्रगीतमन्त्रसाध्या प्रगीतमन्त्रैः साध्या भवेत्। गुणवत्वेन वर्णनात्मिका गुणवत्वात् वर्णनात्मकत्वं तस्याः स्तुतेः भवेत्। तादृशी या स्तुतिः वर्तते सा स्तुतिः स्तोमः इत्युच्यते। स एव डप्रत्ययार्थः प्रकृते डप्रत्ययार्थः स एव वर्तते इति मीमांसकाः कथयन्ति। एवं खलु अग्रे कथयति प्रगीतपञ्चदशमन्त्रपरिमाणकः स्तोमः इत्यर्थः। तत्र तेषां परिगणनायाम् इतोपि एवमुच्यते प्रगीतपञ्चदशमन्त्रपरिमाणकः स्तोमः इति एतादृश्याः स्तुतेः परिमाणः एतावान् भवति इत्युच्यते। मन्त्रपरिमाणः तत्र एतावान् भवति सः स्तोमः इत्युच्यते। अग्रे कथयति पञ्चदशत्वसङ्ख्यात्वपरिमाणं स्तुतौ किं किं पुनः पञ्चदशत्वसङ्ख्यात्मकपरिमाणं स्तुतौ मन्त्रद्वारा बोध्यं नाम तस्यां स्तुतौ एवं रीत्या परिमाणं मन्त्रद्वारा अवगन्तव्यं कथयति। एवञ्च पञ्चदशेन स्तुवते इत्यादौ प्रयोगः कश्चन मीमांसाशास्त्रस्थः स्यात्। पञ्चदशेन स्तुवते इत्यादौ धात्वर्थभूतस्तुतिसामानाधिकरण्यं पञ्चदशादिशब्दानाम् उपपद्यते इत्याहुः इति। स्तुवते नाम स्तुवते इत्यत्र ष्टुञ् स्तुतौ इति धातुः भवति खलु। नाम अस्मिन् प्रयोगे पञ्चदशेन स्तुवते इत्यादौ धात्वर्थभूतस्तुति सामानाधिकरण्यं नाम धात्वर्थभूता या वर्तते स्तुतिः धातोः अर्थः अत्र स्तुतिः ष्टुञ् स्तुतौ इत्युच्यते खलु। तत्सामानाधिकरण्यं पञ्चदशादिशब्दानां नाम पञ्चदशादिशब्दाः ये वर्तन्ते तेषां शब्दानाम् उपपद्यते नाम उत्पद्यते इत्याहुः इति कथयन्ति के मीमांसकाः। मीमांसकास्तु इत्यतः आरभ्यते इत्याहुः एतावत् पर्यन्तम्। इतोपि विशेषपरिज्ञानाय स्तोमशब्दस्य परिज्ञानाय मीमांसाशास्त्रमपि अस्माभिः अवलोकनीयम्
तत्र पौर्वापर्यसम्बन्धपूर्वकम् इमाः पङ्क्तयः अत्र याः प्रदत्ताः व्याख्यात्राः तासां तत्र स्पष्टीकरणं च कर्तव्यम्। सम्यक् कथयति। तन्मतमवलम्ब्याः नाम मीमांसकानां मतम् अवलम्ब्य कथयति कः ग्रन्थकारः किं सोमयागेष्वित्यादि मूले पश्यन्तु। सोमयागेषु छन्दोगैः क्रियमाण नाम छन्दसां गायनं कुर्वन्ति एते छन्दोगाः। छन्दोगैः क्रियमाण पृष्ठादिसंज्ञका स्तुतिः स्तोमः इत्युच्यते। स्तोमस्य परिभाषां कथयन् अस्ति। तत्र व्याख्यात्रा विस्तरेण किञ्चित् कथितं। मीमांसाशास्त्रस्य तत्र अवधारणाम् अथवा प्रामाण्यम् आदाय अस्माकं कृते बोधितं। नाम अयं स्तोमः भवति। नाम सोमयागविशेषेषु छन्दोगाः भवन्ति। तैः क्रियमाणा पृष्ठादिसंज्ञका स्तुतिः नाम काचित् स्तुतिः भवति, कश्चन स्तुतिविशेषः भवति, या पृष्ठादिसंज्ञका स्तुतिः भवति, सा स्तुतिरेव स्तोमः इत्युच्यते। मन्त्रविशेषैः क्रियमाणा काचित् स्तुतिः सोमयागेषु या क्रियते सा स्तुतिरेव स्तोमः भवति इति वयं सरलतया सद्यः अत्र अवगन्तुं शक्नुमः। सम्यक् इति एतावान् विशेषः स्तोमे डविधिः इत्यत्र भवति। 15 स्तोमः, 17 स्तोमः, 21 स्तोमः इत्यादयः प्रयोगास्तु अस्माभिः साधिताः एव। सैद्धान्तिकः विचारः अत्र एतावता अस्माभिः चर्चितः। समीचीनम्। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं वर्तते एवम्। पङ्क्तिविंशतित्रिंशच्चत्वारिंशत्पञ्चाशत् 60 70 90 एवं खलु। एवं रीत्या सूत्रं भवति। अस्मिन् सूत्रे एकमेव पदं भवति। प्रथमाविभक्तेः एकवचनान्तम् इदं पदं भवति। एवं खलु। प्रकृते समाहारद्वन्द्वः वर्तते, अतः विग्रहः द्रष्टव्यः। पङ्क्तिश्च विंशतिश्च त्रिंशच्च चत्वारिंशच्च पञ्चाशच्च षष्टिश्च सप्ततिश्च 80 90 100 एतेषां समाहारद्वन्द्वः भवति। पङ्क्तिविंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि 70 90 100 एवं। समीचीनं। प्रकृतसूत्रं प्रति तदस्य परिमाणम् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अत्र अनुवर्तन्ते। सम्यक्। सूत्रार्थः ज्ञातव्यः। किं च व्याख्याता अग्रे कथयन् अस्ति तदपि पश्यामः। किं कथयति? रूढिशब्दाः निपात्यन्ते इति मूले पश्यन्तु। एते रूढिशब्दाः निपात्यन्ते इत्युच्यते। अर्थात् रूढशब्दाः एते भवन्ति, परम्परया लब्धाः भवन्ति। एते यथा लब्धाः यथा श्रुताः संस्कृतवाङ्मये तद्वत् साक्षात् अत्र सूत्रे निपात्यन्ते। एतेषां निपातनं क्रियते। प्रकृतिप्रत्ययोः तत्र प्रतिपादनम् अकृत्वैव साक्षात् शब्दानां प्रदर्शनम् अथवा पठनं, सूत्रमाध्यमेन पठनं निपातनम् इत्युच्यते इति चापि अस्माभिः बहुषु पर्यायेषु असकृतपूर्वम् उक्तं वर्तते। समीचीनम्। एवं तत्र अग्रे किं कथयति पश्यन्तु। तदस्य परिमाणम् इति शेषः इत्यर्थे इति शेषः नाम अस्मिन् अर्थे एते रूढिशब्दाः निपात्यन्ते इति कथयति। तत्र इदानीं क्रमशः व्याख्याता एकैकस्य शब्दस्य तत्र एकैकस्मिन् शब्दे किं किं निपातितं तं विचारम् अस्माकं पुरतः उपस्थापयिष्यति।
सर्वादौ कः शब्दः दृश्यते? पङ्क्ति इति शब्दः दृश्यते। एवं किल? तत्र कथयति। पञ्चपादाः परिमाणम् अस्य इत्यर्थे पञ्चन् शब्दात् तिप्रत्ययः प्रकृतेष्टिलोपः एवं खलु? नाम पञ्चन् इत्यस्मात् पञ्चपरिमाणम् अस्य इत्यस्मिन् अर्थे एवं खलु? तत्र अवधानं कर्तव्यम्। छन्दः वर्तते किञ्चन, तस्य नाम इदं पङ्क्तिश्छन्दः इति कथयामः खलु? तस्य नाम इदं भवति। कथयति? पञ्चन् शब्दात् ति प्रत्ययः। का स्थितिः जाता? पञ्चन् ति। अग्रे कथयति प्रकृतेष्टिलोपः। पञ्चन् इत्यत्र टिभागः कः? अन्। तस्य टिलोपः नाम तस्य लोपः भवति। निपातनसामर्थ्यादेव इदं सर्वं। का स्थितिः? किं लब्धं? पञ्च्ति। कथयति? चकारस्य कुत्वं पङ्क्ति। अनुस्वारपरसवर्णौ एवं खलु? पङ्क्ति नाम तत्र पञ्चन इत्यत्र यः अनुस्वार नाम नकारः यः भवति तस्य अनुस्वारः अनुस्वारत्वात् परस्वर्णः भवति, परसवर्णत्वात् ञकारः लभ्यते। मूलतः अत्र नकारः अस्ति इति अस्य अभिप्रायः। अनुस्वारपरसवर्णौ इति वचनस्य अभिप्रायः। कथयति? पङ्क्तिरिति रूपं, पङ्क्ति इति रूपं सिद्धं भवति। कोऽर्थः? पङ्क्ति इत्यस्य यद्यपि उक्तमेव मया पूर्वम् अग्रे कथयन् अस्ति। पञ्चाक्षरा पञ्चपदा पङ्क्तिः इति छन्दश्शास्त्रे। पङ्क्तिः नाम छन्दोविशेषः भवति। तत्र पञ्चाक्षरा पञ्चपदा वा पङ्क्तिः भवति इति भावः। पङ्क्तिश्छन्दो भवति इति भावः। छन्दशास्त्रे इत्थम् उच्यते इति प्रथमः शब्दः। प्रथमे शब्दे किं किं निपातितं तद् अस्माभिः दृष्टं। द्वितीयः शब्दः भवति तत्र विंशति इति। पङ्क्तिविंशति विंशति इति। सम्यक्। तद्विषये इदानीं कथयति किं किं निपात्यते। तत्र व्याख्यात्र उच्यमानमस्ति। पश्यन्तु। दशानां वर्गो दशत्। दशानां वर्गः दशत् इत्युच्यते। तद् अस्माभिः अग्रे पठिष्यते। एवं खलु? तत्र वर्गः नाम समूहविशेषः एव। तद् पञ्चदशतौ वर्गे वा इत्यनेन दशत् पञ्चत् पञ्चत् दशत् इत्यनयोः शब्दयोः निपातनं भवति। तत् अग्रिमसूत्रे पठिष्यामः। तर्हि दशानां वर्गः दशत्। कथयति? पञ्चदशतौ वर्गे वा इति वक्ष्यते। नाम अग्रिममेव सूत्रं वक्ष्यते। कथयति? द्वौ दशतौ परिमाणम् अस्य सङ्घस्य इति विंशतिः इति। नाम विंशतिः इत्यस्य एवं रीत्या विग्रहः ज्ञेयः। दशानां वर्गः दशत् इति उक्तं खलु? तर्हि द्वौ दशतौ अर्थात् विंशतिः इत्यर्थः। तदेव कथयन् अस्ति। द्वौ दशतौ परिमाणम् अस्य सङ्घस्य इति विंशतिः। कथं सिद्ध्यति? कथयति? शतिप्रत्ययः कस्मात् शब्दात्? दशत् इति शब्दात् शतिप्रत्ययः। का स्थितिः जायते? दशत् शति। कथयति? प्रकृतेर्विन्भावः। प्रकृतिः का? दशत्। तस्याः स्थाने विन् इति आदेशः। सम्यक्। वस्तुतः द्विदशत् इति प्रकृतिः अत्र। तस्याः द्विदशत् इत्यस्याः स्थाने विन् इति तत्र आदेशः। खलु? का स्थितिः जाता? विन् ति। विन् ति इत्यत्र कथयति? अनुस्वारः नाम नकारस्य स्थाने अनुस्वारः भवति। विन् नैव ति इति प्रत्ययः नास्ति, शति इति प्रत्ययः अस्ति खलु? एवं विंशति नकारस्य अनुस्वारः जातः, विंशतिः इति रूपं च तत्र सिद्धम्। एवं खलु? अग्रे किं कथयति तत् पश्यन्तु।
अत्र सङ्घग्रहणमनुवर्तते संख्यायाः संज्ञा सङ्घसूत्राध्ययनेषु इत्यस्मात् सूत्रात् सङ्घग्रहणम् अत्र अनुवर्तते इति भावः। एवं किल कथयति तथा च गवां विंशतिरिति भवति इति। नाम गवां विंशतिः इत्यपि प्रयोगः भवति इति। अर्थात् संख्यार्थे अपि एषा संख्या उपयुज्यते प्रयुज्यते इत्यर्थः। विंशतिः गावः इति संख्येयार्थे तु प्रयुज्यते एव, परन्तु सङ्घग्रहण सामर्थ्यात् प्रकृते संख्यार्थे अपि विंशतिः इति संख्या उपयुज्यते। गवां विंशतिः। अग्रे कथयति सङ्घसङ्घिनोस्तादात्म्यविवक्षायां तु। एवं किल सङ्घः नाम समूहविशेषः, सङ्घिनः नाम समूहावयवाः, समूहावयवभूताः। तयोः तादात्म्यविवक्षायां तु नाम एकत्वविवक्षायां तु विंशतिर्गावः इति भवति। नाम संख्येयार्थे अपि तत्र प्रयोगः कर्तुं शक्यते विंशतिः गावः। अन्यथा तत्र गवां विंशतिः इति संख्यार्थे अपि अयं प्रयोगः भवत्येव इति प्रतिपाद्यते। यद्यपि मूले अयं विषयः नास्ति, अस्माभिः चिन्त्यते। एवं किल। अग्रे कथयति स्वभावात् एकवचनं स्त्रीत्वं च। नाम विंशतिशब्दस्य स्वभावादेव तत्र एकवचनं स्त्रीत्वं च अवगन्तव्यम्। एवमेव त्रिंशदादावपि 30, 40, 50, 60, 70, 90, 100 शतम् इति न 90 एतावत् पर्यन्तं। तत्रापि स्वभावात् स्त्रीलिङ्गत्वं बोध्यम् इति भावः। समीचीनं। तत्र कोशप्रामाण्यमपि ददाति। कथयति अग्रे विंशत्याद्याः सदैकत्वे संख्याया विंशत्याद्याः सदैकत्वे संख्याः संख्येयसंख्ययोः। विंशत्याद्याः संख्याः सर्वदा संख्यार्थे च अपि प्रयुज्यन्ते। संख्येयार्थे अपि प्रयुज्यन्ते, संख्यार्थे चापि प्रयुज्यन्ते इति भावः। तासु च 90 स्त्रियः। नाम 20 आरभ्य 90 पूर्वम् अथवा 90 इति यावत् पर्यन्तं श्रूयते तावत् पर्यन्तम् इमाः संख्याः स्त्रीलिङ्गे भवन्ति इति भावः। सम्यक्। इति अमरः इति अमरकोशे उच्यते। तदेव अमरकोशे अपि भाष्यादिसिद्धान्तान् पुरस्कृत्य एवं प्रतिपादितम् अस्ति। सम्यक्। कथयति इदानीं 20 शब्दविषये अपि दृष्टम्। अग्रे कः शब्दः अस्ति? 30 इति शब्दः वर्तते। तत्र कथयति 13तः प्रमाणम् अस्य। दशत् इत्यस्य च अर्थः दशानां वर्गः दशत् इति अस्माभिः पूर्वं पठितमेव। एवं खलु। तर्हि कथयति 13तः परिमाणम् अस्य सङ्घस्य नाम समूहस्य इति 30। सम्यक्। कथयति शतप्रत्ययः अर्थात् 30 इति शब्दात् शतप्रत्ययः भवति। प्रकृतेः 3 भावः। 30 इति शब्दस्य स्थाने 3 इति भावः भवति। तर्हि किं जायते? 30 नकारस्य अनुस्वारः भवति 30 इति लभ्यते। 30 शब्दः एवं सिद्धः भवति स्त्रीलिङ्गे तकारान्तः। अग्रे तत्र 40 शब्दः वर्तते। तत्र उच्यते 14 परिमाणम् अस्य सङ्घस्य 40। अत्रापि तदेव शतप्रत्ययः भवति। कथयति प्रकृतेः 40 भावः। प्रकृतिः या वर्तते तस्याः स्थाने 40
नैव तस्याः स्थाने चत्वारिन् भावः प्रकृत्याः स्थाने चत्वारिन् इति आदेशः भवति। प्रकृतिः का अत्र चतुर्दशत् इति प्रकृतिः ग्राह्या, तस्याः स्थाने चत्वारिन् इति आदेशः। शत् प्रत्ययः चत्वारिन् शत्, तदनन्तरं तदेव नकारस्य अनुस्वारः भवति चत्वारिंशत् इति रूपम् अत्र सिद्धं भवति। समीचीनं। ततः अग्रे चत्वारिंशत् इत्यतः अनन्तरं सूत्रे वयं यं शब्दं पश्यन्तः स्मः सः शब्दः वर्तते 50। तद्विषये कथयति। 15तः परिमाणम् अस्य सङ्घस्य 50 कथयति। शत् प्रत्ययः प्रकृतेः पञ्चादेशः। प्रकृतिः या वर्तते तस्याः स्थाने पञ्चा इति आकारान्तः आदेशः भवति। शत् प्रत्ययः प्रकृतिः का अत्र 15 इति प्रकृतिः। तर्हि 50 मेलनेन 50 इति रूपं सिद्धं भवति। सम्यक्। तदनन्तरम् अग्रे उच्यते 16तः परिमाणम् अस्य सङ्घस्य 60 इति रूपं साध्यते। यतः सूत्रे 50 एतदनन्तरं 60 इति शब्दः अस्ति खलु। 60 तद्विषये कथयति। तिप्रत्ययः प्रकृतेः षष्, नाम अत्र प्रकृतिः भवति 16, तस्याः स्थाने षष् इति षकारान्तः आदेशः भवति, तिप्रत्ययश्च भवति। सम्यक्। षषति ष्टुत्वं भवति। षष्टि सुप्रत्ययः सस्य रुत्वे विसर्गे सति 60 इति रूपं सिद्धं भवति। कथयति। जष्ट्वाभावश्च, नाम जष्ट्वस्य अभावः, अन्यथा षकारस्य स्थाने डकारः आगच्छेत्। षड्टि किमपि अनिष्टं रूपं स्यात्। अतः जष्ट्वाभावः अपि अत्र निपातनवशात् अवगन्तव्यः। सम्यक्। अग्रिमः शब्दः वर्तते सूत्रे 70। तत्र कथयति 17तः परिमाणम् अस्य सङ्घस्य 70। सम्यक्। तत्र दशत् शब्दस्य अर्थं वयं जानीमः, अतः अत्र 17 इति प्रकृतिः भवति। तस्मात् तस्याः प्रकृतेः कथयति तिप्रत्ययः, नाम तिप्रत्ययो भवति। सम्यक्। अतः 17 प्रकृतेः सप्तादेशः। प्रकृतिः या वर्तते तस्याः स्थाने 7 इति आदेशः भवति। अतः 70 सुप्रत्ययः सस्य रुत्वे विसर्गे सति 70 इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः कथयति। अष्टौदशतः परिमाणम् अस्य सङ्घस्य इति 80। सम्यक्। अत्रापि 18 इति प्रकृतिः भवति, तस्याः तिप्रत्ययः भवति। एवं खलु। अतः तत्र 18 कथयति प्रकृतेः 80 इति आदेशः। नाम प्रकृतिः या वर्तते तस्याः स्थाने 80 इति आदेशो भवति। अतः 80 तिप्रत्ययः अस्ति खलु। 80 इति रूपं सिद्धं भवति। सुप्रत्यये सति 80 इति। सम्यक्। सूत्रे अग्रिमः शब्दः अस्ति 90। तद्विषये कथयति। 19तः परिमाणम् अस्य सङ्घस्य, नाम समूहविशेषस्य, सः सङ्घः 90 इत्युच्यते। तर्हि तत्र 19 इति प्रकृतिः भवति, तस्याः तिप्रत्ययः निपात्यते। प्रकृतेः नवादेशः। प्रकृतिः तत्र 19 इति या प्रकृतिः वर्तते तस्याः स्थाने 9 इति आदेशः अपि निपात्यते। अतः 90 मेलनेन 90 इति शब्दः सिद्धः भवति। सुप्रत्ययः ततः ऋत्वविसर्गे सति 90 इति रूपं सिद्धं भवति। समीचीनं। ततः अग्रे कथयति। 10तः परिमाणम् अस्य सङ्घस्य
इदानीम् अग्रे शतशब्दः अस्ति खलु अन्ते सूत्रस्य, तद्विषये कथयन् अस्ति। दशतः परिमाणम् अस्य सङ्घस्य इति शतं। तर्हि तत्र दशत् इति प्रकृतिः भवति, ततः तप् प्रत्ययः कथयति अग्रे, तप् प्रत्ययः प्रकृतेः शादेशश्च। दशत् इत्यस्य स्थाने श इति आदेशः भवति, तप् प्रत्ययः च अत्र निवातितः भवति, शत। तदनन्तरं सुप्रत्ययः भवति, तस्य स्थाने पूर्वरूपं शतम् इति रूपं सिद्धं भवति। शतशब्दः नपुंसकलिङ्गे, ततः च अग्रे संख्याः नपुंसकलिङ्गे भवन्ति। कोटि इत्यादयः काचित् स्त्रीलिङ्गे अपि अग्रे श्रूयन्ते। कथयति एतत् सर्वं भाष्ये स्पष्टं, नाम इदं सर्वम् अस्माभिः स्वयं नोक्तं, यदत्र किं किं निपातितं वर्तते भाष्यकारेण महर्षिणा पतञ्जलिना इदमुच्यते, अतः अस्माभिः ततः एव इदं विवरणं स्वीकृत्य अत्र स्थापितं वर्तते इति भावः। समीचीनम्। अग्रे कथयति, किं कथयति पश्यन्तु। एतानि अव्युत्पन्नप्रातिपदिकानि इति तु भाष्यनिष्कर्षः, नाम भाष्यस्य निष्कर्षः कः, यत् प्रकृति नाम इमानि अव्युत्पन्नानि एव प्रातिपदिकानि वर्तन्ते, एतेषां प्रकृतिप्रत्ययविभागः तु केवलः स्पष्टतायै अथवा अर्थस्य सामान्येन अवगमनाय क्रियते, वस्तुतः अत्र प्रकृतिप्रत्ययविभाग एव न सम्भवति इति। समीचीनम्। इति एतावान् विशेषः अस्मिन् सूत्रे अस्ति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं। तत्र उच्यते पञ्चदशतौ वर्गे वा इति सूत्रे। तत्र पञ्चदशतौ इति एकं पदं वर्तते। प्रथमाविभक्तेः द्विवचनान्तम् इदं पदं भवति। वर्गे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। वा इति अव्ययपदं भवति। समीचीनम्। तत्र प्रकृतसूत्रं प्रति तदस्य परिमाणम् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात्वा इत्येते च अधिकाराः लभ्यन्ते। समीचीनम्। तत्र सूत्रार्थः व्याख्यात्रा उच्यते पञ्चदश वा परिमाणम् अस्य वर्गस्य इत्यर्थे एतौ निपात्येते इति। एतौ कौ इति चेत् पञ्चत् इति शब्दः, दशत् इति च शब्दः। सम्यक्। अग्रे कथयति पञ्चद्वर्ग इति मूले पश्यन्तु। पञ्चपरिमाणम् अस्य पञ्चवर्गः इति कथयति व्याख्याता। पञ्चपरिमाणम् अस्य इत्यर्थे पञ्चन् शब्दात् डतिप्रत्ययः, अनयोः अपि निपातनमेव अस्ति अत्र। सम्यक् कथयति। तत्र इकारः उच्चारणार्थः क्व डति इत्यत्र। डकारस्य इति संज्ञा भवति, किमवशिष्यते? अत्। का स्थितिः जायते? पञ्चन् अत्। कथयति टेः इति टिलोपः। डितप्रत्ययः परतः वर्तते इति कृत्वा टेः इत्यनेन लोपः भवति, टेर्लोपः भवति। अतः पञ्च अत् पञ्चत् इति रूपं सिद्धं भवति। तर्हि अयं वर्गः पञ्चत् वर्तते इति भावः। समीचीनम्। एषः शब्दः एवं रीत्या साध्यते। दशत्, मूले दशत् इति उदाहरणं दत्तम् एवं खलु। कथयति दश परिमाणम् अस्य वर्गस्य, एवं खलु। अग्रे किं कथयति? दश परिमाणम् अस्य वर्गस्य
इति विग्रहः दशति इति उदाहरणसन्दर्भे कथयन्नस्ति। सम्यक्। अग्रे कथयति डति डित्वात् टिलोपः। डति प्रत्ययः अत्र भवति दशन् इति शब्दात्, अतः तस्मात् प्रकृते नाम सः च यः प्रत्ययः डति इति वर्तते सः डित् वर्तते इति कृत्वा तत्र टेर् लोपः भवति। अतः दशत् अपि च दशन् इत्यत्र नकारान्ता संख्या वर्तते खलु, दशन् अपि च डति अति अत् अवशिष्यते, तस्य टेर् लोपः दश् अत् दशत् इति रूपं सिद्धं भवति इत्यर्थः। कथयति एतदर्थमेव डित्वं न एतदर्थमेव प्रकृते डति प्रत्यये डति इत्यस्य डित्वं परिकल्प्यते इति। सम्यक्। पक्षे इति मूले पश्यन्तु, पक्षे पञ्चकः दशकः इति रूपद्वयमपि दृश्यते खलु। तत्र कथयति डत्यभावपक्षे संख्यायाः इति कन् इत्यर्थः। संख्याया अतिशदन्तायाः कन् इत्यनेन सूत्रेण पक्षे कन् प्रत्ययोऽपि भवति इति भावः। सम्यक्। अग्रे कथयति अस्मिन् सूत्रे एतावानेव विशेषः भवति। अधुना वयम् अग्रिमं सूत्रं प्रविशामः, अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवं 43 संज्ञायां डण् इति। समीचीनं। तत्र पदपरिचयः प्राप्तव्यः। 43 षष्ठीविभक्तेः द्विवचनम् अत्र भवति। ब्राह्मणे इत्यत्र सप्तमी विभक्तिः एकवचनं च भवति। सम्यक्। संज्ञायाम् इत्यत्र सप्तमी विभक्तिः भवति, एकवचनं च भवति। डण् इत्यत्र प्रथमा विभक्तिः भवति, एकवचनं च भवति। सम्यक्। प्रकृते तदस्य परिमाणम् इति सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति इमे च अधिकाराः अत्र लभ्यन्ते। समीचीनं। प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्यपि अस्तु। किं कथयति व्याख्यातः तत् पश्यामः। कथयति तदस्य परिमाणम् इत्यर्थे परिमाणिनि ब्राह्मणे 43 ब्राह्मणे संज्ञायां डण् इत्युच्यते। सम्यक्। तदस्य परिमाणम् इत्यर्थे परिमाणिनि ब्राह्मणे वाच्ये, परिमाणी अत्र कः परिमाणमस्य अस्ति इति परिमाणी सः कः तत् किमत्र पदवाच्यं स्यात्, ब्राह्मणं स्यात्। कथयति ब्राह्मणे वाच्ये 43 नाम 30 इति शब्दात् 40 इति शब्दात् च डण् स्यादित्यर्थः। डण् इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तत्र ब्राह्मणं नाम किम् इति कथयति आदौ। कथयति ब्राह्मणं वेदेषु मन्त्रव्यतिरिक्तो भागः, नाम मन्त्रात् व्यतिरिक्तः भिन्नः यः भागः भवति सः तत्र तद् ब्राह्मणम् इत्युच्यते। एकः ब्राह्मणः भवति वर्णविशेषः, सः शब्दस्तु पुल्लिङ्गे, परन्तु ग्रन्थविशेषः अथवा वेदव्यतिरिक्तभागविशेषः तत्तु ब्राह्मणम् इति नपुंसकलिङ्गे व्यवह्रियते। सम्यक्। कथयति मूले पश्यन्तु 30 परिमाणम् येषां ब्राह्मणानाम् इति 30 ब्राह्मणानि एवं खलु। तर्हि तत्र 30 शब्दात् डण् प्रत्ययः भवति, डण् इत्यस्य अवशिष्यते। तत्र कथयति पश्यन्तु डित्वात् टेः इति टिलोपः। ब्राह्मण डण् ब्राह्मण ब्राह्मण नैव क्षन्तव्य 30 इति तस्मात् खलु प्रत्ययः। 30 डण् 30 टिलोपः टेः इत्यनेन टिलोपः आदिवृद्धिश्च डण् अणित् अस्ति अतः कृत्वा 30 ब्राह्मणानि इति नपुंसकलिङ्गे भवति इति कृत्वा तस्य विशेषणमपि इदं 30
इति फलानि इतिवत् सिद्धं भवति इति भावः। सम्यक्। एवमेव चात्वारिंशानि इत्यपि कथं तत्र विग्रहः? 40 अध्यायाः येषां ब्राह्मणानाम् इति चात्वारिंशानि ब्राह्मणानि इति च रूपं तत्र सिद्धं भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे आर्हीयप्रकरणस्यास्य 12 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।